ओम अरुणां करुणां तरंगिताक्षिं द्रुतपाशां कुशबाणचापहस्तां अणिमादिभिरावृतां मयूरवैरहमित्येव विभावये भवानिम्। अथ अष्टमोऽध्यायः। ऋषिर्वाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिने बहुलेषु च सैन्येषु शयितेष्वसुरेश्वरः ततः कोपपराधीना चेतः शुम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः अद्य सर्वबलैर्दैत्याः षडशीतिरुदायुधाः कम्बूनां चतुरशीतिर्निर्यान्तो स्वबलैर्वृताः कोटिवीर्याणि पञ्चाशद् असुराणां कुलानि वै शतं कुलानि धौम्राणां निर्गच्छन्तु ममग्नया कालकादौ ह्यदा मौर्याः कालकेयास्तथा सुराः युद्धाय सज्जा निर्यान्तु आज्ञाया त्वरिता मम इत्याज्ञाप्या सुरपतिः शुम्भो भैरवशासनः निर्जगाम महासैन्य सहस्रैर्बहुभिर्वृतः आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणम् ज्यास्वनैः पूरयामास धरणी गगनान्तरम् ततः सिंहो महानाद मतीव कृतवान् नृप घण्टास्वनेन तान्नाद नम्बिका चोपब्रह्मयत् धनुजा सिंहघण्टानां नादापूरितदिङ्मुखा निनादैर्भीषणैः काली जिज्ञे विस्तारितानना तं निनादमुपश्रुत्य दैत्यसैन्यैश्चतुर्दिशम् देवी सिंहस्तथा काली सरोषैः परिवारिताः एतस्मिन्नन्तरे भूप विनाशाय सुरद्विषाम् भवायामरसिंहानाम् अतिवीर्यबलान्विताः ब्रह्मेश गुहविष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः यस्य देवस्य यद्रूपं यथा भूषणवाहनम् तद्वदेव हि तच्छक्ति रसुरान्यो धुमाययौ हंसयुक्तविमानाग्रे साक्षसूत्रकमण्डलो आयाता ब्रह्मणः शक्तिर् ब्रह्माणि साभिधीयते माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महाही वलया प्राप्ता
चंद्ररेखा विभूषण। कौमारी शक्ति हस्ताच मयूरवर वाहना योद्धूमभ्याययो दैत्या नम्बिका गुहरूपिणी। तथैव वैष्णवी शक्तिर् गरुडोपरि संस्थिता शंखचक्र गदाशांग खड्गहस्ताभ्युपाययौ यज्ञवाराह मतुलं रूपं या बिभ्रतो हरे शक्तिस्ताप्याययौ तत्र वाराहिं बिभ्रति तनु। नारसिंही नृसिंहस्य बिभ्रति सदृशं वपु प्राप्ता तत्र सताक्षेप क्षिप्तनक्षत्र संहति। वज्रहस्ता तथैवेन्द्री गजराजो परिस्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा। ततः परिवृतस्ताभिः रीशानो देवशक्तिभिः हन्यन्तामसुरा शीघ्रं मम प्रीत्याः चण्डिकां। ततो देव शरीरात्तु विनिष्क्रान्तातिभीषणा चण्डिका शक्तिरत्युग्रा शिवाशतनिनादिनी। सा चाह धूम्रजटिल मीशानामपराजिता दूतत्वं गच्छ भगवन् पार्श्वं शुम्भनि शुम्भयो। ब्रूहि शुम्भं निशुम्भं च दानावावति गर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिता। त्रैलोक्यमिन्द्रो लभतां देवः सन्तुहविर्भुजः यूयं प्रयात पातालं यदि जीवितुमिच्छथ। बलावले पादथ चेद् भवन्तो युद्धकांक्षिणः तदागच्छत तृप्त्यन्तो मच्छिवापिशितेन व। यतो नियुक्तो दौत्येन तया देव्या शिवः स्वयं शिवदूतीति लोकेऽस्मिन् स्ततः स्वाख्यातिमागता। तेऽपि श्रुत्वा वचो देव्या शर्व्याख्यातं महासुरा अमर्षा पूरिता जग्मु यत्र कात्यायनी स्थिता। ततः प्रथममेवाग्रे शरशक्तृष्टिवृष्टिभिः ववर्षुरुद्धतामर्षा सां देवी ममरारय। सा च तान् प्रहितान् बाणान् चूलशक्तिपरश्वधान् चिच्छेदलीलयात्मात धनुर्मुक्त्यैर्महेशुभिः। तस्याग्रतस्तथा काली शूलपातविदारितान् खट्वाङ्गपोथितांश्चारिन् कुर्वती व्यचरत्तदा। कमण्डलो जलाक्षेप हतवीर्यान् हतोजसः ब्रह्माणि चाकरोच्छत्रुन् येन येन स्मधावति। माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्यान्जघान कौमारी तथा शक्त्यातिकोपना।
ऐन्द्री कुलिशपातेन शतशो दैत्यदानवाः पेतुर्विदारितः पृथ्व्याम् रुधिरौघप्रवर्षिणः तुण्डप्रहार विध्वस्ता द्रष्टाङ्ग्रक्षत वक्षसः वाराहमूर्त्यान्यपतम् चक्रेण च विदारिता नखैर्विदारिताश्चान्यान् भक्षयन्ति महासुरान् नारसिंही च चाराजौ नादापूर्णदिगम्बरा चण्डाटहासैरसुराः शिवदूत्यभिदूषिताः पेतु पृथिव्यां पतितां स्तांशखादाथ सा तदा इति मातृगणं क्रुद्धं मर्दयन्तं महासुरान् द्रष्ट्वाभ्युपायैर्विविधैर्नेषुर्देवारिसैनिकाः पलायन परान् द्रष्ट्वा दैत्यान् मातृगणार्दितान् योद्धुमभ्याययौ क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दूर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति मे दिन्या तत्प्रमाणो महासुरः युधे स गदा पाणिरिन्द्रशक्त्या महासुरः ततश्चैद्री स्ववज्रेण रक्तबीजमताडयत् कुलीशेनाहतस्याशु बहु शुश्रावशोणितम् समुत्तस्थूस्ततो योधा स्तद्रूपास्तपराक्रमाः यावन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः तावन्तः पुरुषा जाता स्तद्वीर्यबलविक्रमाः ये चापि युयुधुस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरत्युग्र शस्त्रपातातिभीषणम् पुनश्च वज्रपातेन क्षतमस्य शिरो यदा ववाह रक्तं पुरुषा स्ततो जातः सहस्रशः वैष्णवी समरे चैनं चक्रेणाभिजघानः गदया ताडयामास ऐन्द्री तमसुरेश्वरम् वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवै सहस्रशो जगद्व्याप्तम् तत्प्रमाणैर्महासुरैः शक्त्या जघान कौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् स चापि गदया दैत्यः सर्वा एवाहनत् पृथक् मातृः कोपसमाविष्टो रक्तबीजो महासुरः तस्याहतस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तौघ स्तेनासं शतशोऽसुराः तैश्चासुरासक्सम्भूतै रसुरैः सकलं जगत् व्याप्तमासित्ततो देवा भयमाजग्मुरुत्तमम् तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच काली चामुण्डे विस्तीर्णवदनं कुरु मच्छस्रपातसम्भूतान् रक्तबिन्दुन् महासुरान् रक्तबिन्दोः
प्रतिच्छत्वं वक्त्रेणानेन वेगिना भक्षयन्ति चररणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्यः क्षीणरक्तो गमिष्यति भक्ष्यमाणास्त्वया चोग्रा न चोत्पश्यन्ति चापरे इत्युक्त्वा तां ततो देवी शूलेनाभिजघानतम् मुखेन काली जगृहे रक्तबीजस्य शोणितम् ततो सा वाजघानाथ गदया तत्र चण्डिकाम् न चास्या वेदनां चक्रे गदापातोल्पिकामपि तस्याः तस्य देहात्तु बहु शुश्रावशोणितम् यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतिच्छति मुखे समुद्गता येस्या रक्तपातान् महासुराः तांश्चखादाथ चामुण्डा पपौ तस्य च शोणितम् देवी शूलेन वज्रेण बाणैरसिविरुष्टिभिः जघान रक्तबीजं तं चामुण्डापीतशोणितम् सपपातमहीपृष्टे शस्त्रसङ्घसमाहतः नीरक्तश्च महीपालो रक्तबीजो महासुरः ततस्ते हर्षमतुल मवापुश्री दशा नृप तेषां मातृगणो जातो न नर्ताश्रं मदोद्धत श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये सत्यासन्तु श्रीजगदम्बार्पणमस्तु। ॐ अरुणां करुणां तरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृताम् मयूरवैरहमित्येव विभावये भवानीम्।